परब्रह्मणे नमः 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 अरुणायनमहं अचलायनमहं रतनायनमहं रामकृष्णायनमनुनारायणीयध्वनि बुद्धय्यव दशकौ वामनावतारं मतं श्लोकालु चक्रेण संयतिहतोऽपि बलिर्महात्मा शुक्रेण जीवितनु क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकी चक्रेवसे स तव चक्रमुखादमीतः पुत्रार्तिदर्शनवसा तं कास्यपं निजपतिं शरणं प्रपन्न कत्तु जनं तदुदितं हि पयोव्रताख्यम् सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधो त्वयि नीनमतेरमुष्या श्यामश्चतुर्भुजवपु स्वयमाविरासि नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासी त्वं कास्यपे तपति सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूतचप्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षै हर्षाकुले सुरकुले कुततुर्यघोषे भद्वाञ्जलिं जय जयेति जये नृतः पितृज्ञा त्वं दक्षणे पटुतमं पटुरूपमाध तावत् दण्डाजिना क्षवलया अर्चमानः दे दीप्यमानवपुरी सकृताग्निकार्य त्वं प्रास्ति धावगृहं प्रकृताश्वमेधं गात्रेण भाविमहिमोचितगौरवं प्राक् यावृण्वतेव धरणीं चलयन्नयासि छत्रं परोष्मतिरणार्थमिव ददानो दण्डं च दानवजनेष्विव सन्धाति तां नर्मदोत्तरतटे हयमेधसाला आसे दुषी त्वयि रुचा तवरुद्धनेत्रैः भाश्वान्तिमेष दह नो नु योगी नु कोऽयमिति सुक्रमुखै स सन्ति आनीतमासुभृगुभिर्महसा विभूतैः त्वां रम्यरूपमसुरः भक्त्या समेत्य सुकृती परिशिष्यपादौ तत् मूर्धनि तीर्थतीर्थम् प्रह्लादवं स च तया क्रतुभिर्विजेषु विश्वासतोऽनुतदिदं विहितोऽभिरेभे यत्ते पदाम्बुगिरिसस्यशिरोऽभिलाल्यं सत्वं विभो गुरुपुरालय पालयेधा।